वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य नवाह्निकमहाभाष्ये अष्टमाह्निके स्थानिवत्वप्राप्तदोषणपरिहाराः इति पाठ्यांशम् अध्यापयामि। अस्य पाठ्यांशस्य मुख्याः अंशाः भवन्ति उभयेत्यत्र तयबन्ततया प्रथमचरमे इत्यादि सूत्रेण ज्यसि विकल्पेन सर्वनामसंज्ञा प्राप्नोति, अतः तस्य वारणं कथं स्थानिवद्भावेन उभयशब्दस्य तयबन्तत्वं वर्तते, अतः विकल्पेन सर्वनामसंज्ञापत्तिः इति दोषः। तस्य परिहारः उक्तः। द्वितीयः अंशः जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति। एकस्मिन् बहुवचनं तत्र दोषः आगच्छति। कुत्र? व्रीहिभ्यः एकवचने प्रयोक्तव्ये बहुवचनम् उक्तं, तत्र स्थानिवद्भावेन यदि ङेत्वम् एकवचनत्वम् अतिदिश्येत तर्हि घेर्ङिति इति गुणापत्तिः दोषः उक्तः। तस्य परिहारोऽपि उक्तः। तृतीयः अंशः ज्ञाग्रहणे अदीर्घः न स्थानिवत्। ज्ञाग्रहणे अदीर्घः स्थानिवत् न भवति इति वक्तव्यम् इति। नो चेत् अतिखट्वः इत्यादौ स्थानिवद्भावेन आबन्तत्वात् हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् इति सूत्रेण सुलोपापत्तिः दोषः। अयमपि दोषः परिहृतः। चतुर्थः अंशः आहिभुवोः ईट् प्रतिषेधः इति। आहिभुवोः ईट् प्रसज्येत, तस्य प्रतिषेधः वक्तव्यः। आत्थ अभूत् प्रथमस्थले ब्रवईट् इति सूत्रेण, द्वितीयस्थले अस्थिसिचोपृक्ते इति सूत्रेण च ईडागमः प्राप्नोति स्थानिवद्भावात्। तस्य प्रतिषेधः वक्तव्यः इत्युक्तं। तस्यापि परिहारः उक्तः। वध्यादेशे वृद्धितत्वप्रतिषेधः। वध्यादेशे वृद्धितत्वप्रतिषेधः। वधकः वधकं तत्र वृद्धिः प्राप्नोति, एवमेव तत्वं प्राप्नोति। अत उपधायाः इति उपधावृद्धिः हनस्तोचिन्नमुलोः अनेन सूत्रेण अंगत्वातिदेशे हन्त्वातिदेशे तत्वं प्राप्नोति। तस्यापि समाधानम् उक्तम्। अन्तिमः अंशः इड्विधिश्च। कुत्र? आवधिशिष्ट। आवधिशिष्ट तत्र एकाच उपदेशे अनुदात्तात् इन्निषेधः प्राप्नोति, इडागमः न स्यात्। तस्यापि परिहारः उक्तः। अनन्तरम् आकारान्तात् नुक्षुक् प्रतिषेधः। विलापयति भापयति प्रथमस्थले स्थानिवत्वेन नुगागमः प्राप्नोति। नीनोः नुग्लुकौ नुगागमः प्राप्नोति। भापयति इत्यत्र शुगागमः प्राप्नोति। अतः
तयोः प्रतिषेधः वक्तव्यः इति तस्यापि समाधानम् उक्तम्। एते अस्य पाठ्यांशस्य मुख्याः अंशाः। उपोद्घातः स्थानिवदादेशो नल्विधौ इत्युक्तम्। आदेशः स्थानिवद् भवति इति। अल्विधौ स्थानिवद्भावः न भवति, अलाश्रये विधौ स्थानिवद्भावः न भवति इत्यपि उक्तम्। विधिग्रहणात् यत्र प्राधान्येन अप्राधान्येन वा अलाश्रयणं तत्र सर्वत्रापि अनल्विधौ इति निषेधः प्रवर्तते इति एते अंशाः पूर्वं प्रस्तुताः। इदानीं यदि स्थानिवद्भावः स्वीक्रियेत तर्हि त्रयोदश दोषाः उक्ताः। तेषां परिहारोपायाः अपि उक्ताः। अस्मिन् पाठ्यांशे 7 दोषाः प्रस्तूयन्ते। उभयशब्दः वर्तते। अयं तयबन्तः भवति। कथं? तयपः अयच् आदेशः कृतः। स्थानिवद्भावेन उभयशब्दः तयबन्तः भवति। यदि तयबन्तः भवति तर्हि प्रथमचर्म इत्यादि सूत्रेण तयबन्तत्वेन जसि विकल्पेन सर्वनाम संज्ञा प्राप्नोति। अयं दोषः। नाम विकल्पेन सर्वनाम संज्ञा इष्यते वा न? यथा प्रथमे प्रथमाः तत्र विकल्पेन सर्वनाम संज्ञा इष्टा, अत्र तु नेष्यते इति एकः दोषः। तस्य समाधानं तयपः अयजादेशः न, किन्तु अयच् प्रत्ययान्तरं भवति इति। अन्यः दोषः जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति दोषः उक्तः। जात्याख्यायाम् एकस्मिन् बहुवचनं प्रयोक्तव्यम्। उदाहरणं यथा व्रीहिभ्यः एकवचने प्रयोक्तव्ये बहुवचनं तत्र प्रयुक्तम् इति। अर्थात् एकवचनस्य स्थाने बहुवचनम् इति तस्य अभिप्रायः। तत्र स्थानिवद्भावेन यदि ङेत्वम् अतिदिश्येत तर्हि घेर्ङिति इति सूत्रेण गुणः प्रसज्येत। अर्थातिदेशेन अयं दोषः परिहृतः। ञाप्ग्रहणे अदीर्घः स्थानिवत् न भवति इति वक्तव्यम् इति दोषः। ञाप्ग्रहणे अदीर्घः न स्थानिवत्, नो चेत् अतिखट्वः। तत्र स्थानिवद्भावेन आबन्तत्वात् हल्ङ्याभ्य सूत्रेण सुलोपः प्रसज्येत। अयं दोषः। तस्य परिहारः हल्ङ्याभ्यो दीर्घात् इति वर्तते। दीर्घग्रहणेन अयं दोषः परिहृतः। अन्यः अंशः वर्तते आहिभुवोः स्थानिवद्भावेन असधातुत्वं ब्रूयि धातुत्वं। कुत्र? आत्थ ब्रूयि धातोः आहादेशे, नाम लट् मध्यमपुरुष एकवचने आहादेशे आत्थ इति रूपं। तत्र यदि ब्रूयि धातुत्वम् अतिदिश्येत तर्हि ईडागमः ब्रुवयीट् ईडागमः स्यात् इति दोषः। अयमपि वारितः। एवम् आसीत् इत्यत्र यथा ईडागमः अस्ति सिचो पृक्ते ईडागमः भवति, तद्वत् अभूत् असधातोः भू आदेशः तत्रापि ईडागमः प्रसज्येत इति दोषः। सोऽपि परिहृतः।
अन्यः दोषः उक्तः वध्यादेशे वृद्धितत्त्वप्रतिषेधः इति। वधकः इत्यत्र हनधातोः नुवल् प्रत्ययः वधादेशः। तत्र स्थानिवद्भावेन अदुपधत्व संपादनात् अंगत्वात् वृद्धिः प्राप्नोति। एवं हनस्तोचिन्नमुलोः अनेन सूत्रेण तत्त्वं प्राप्नोति। अयं दोषः। तस्य परिहारः उक्तः अयं नुल् प्रत्ययः न किन्तु औणादिकः कुन् प्रत्ययः इति। एतादृशाः अंशाः अत्र प्रस्तूयन्ते। स्थानिवद्भाव स्वीकारे त्रयोदश दोषाः प्रदर्शिताः। तेषु प्रथमः दोषः तस्य दोषः तयादेशे उभये प्रतिषेधः इति। उभये प्रतिषेधः उभय शब्दः तस्य प्रक्रिया कथमिति एकवारं विचारयामः। द्वित्रिभ्यां तयस्य यद्वा इति एकं सूत्रं। संख्याया अवयवे तयप् इति अन्यत् सूत्रम्। उभादुदात्तो नित्यम् इत्येकं सूत्रम्। संख्यायाः अवयवे तयप्। संख्यायाः अवयवे अर्थे तयप् प्रत्ययः। पंच अवयवाः अस्य पंचतयम् इति। तदनन्तरं सूत्रं किं वर्तते? द्वित्रिभ्यां तयस्य यज्वा। द्वित्रिभ्यां तयप्रत्ययस्य अयजादेशः विधीयते। द्वयं द्वितयं रूपद्वयमपि समीचीनम्। तदनन्तरसूत्रं वर्तते उभादुदात्तो नित्यम् इति। उभशब्दात् परस्य तयप्रत्ययस्य अयजादेशः। इदानीम् उभौ अवयवौ यस्य उभशब्दात् संख्यायाः अवयवे तयप्रत्ययः। उभादुदात्तो नित्यम् अनेन सूत्रेण अयजादेशः। उभय इदानीं स्थानिवद्भावः क्रियते। यदि स्थानिवद्भावः तर्हि अयजन्तत्वं वर्तते। अयजन्तत्वेन प्रथमचरमतयाल्पार्थकतिपयनियमाश्च जसि विकल्पेन सर्वनामसंज्ञा विधीयते। यदि विकल्पेन सर्वनामसंज्ञा स्यात् तर्हि तत्र रूपद्वयं स्यात्। कुतः? यदि सर्वनामसंज्ञा तर्हि जशि सर्वे इतिवत् उभये, नो चेत् रामाः इतिवत् उभयाः इति अनिष्टं रूपं वक्तव्यम्। अयं दोषः। यथा प्रथमे प्रथमाः तद्वदत्रापि विकल्पेन जसि सर्वनामसंज्ञा प्रसज्येत इति प्रथमः दोषः। तस्य परिहारः उक्तः अयच् प्रत्ययान्तरम् इति। अत्र तय इत्यस्य अयच् इति आदेशः न। यदि आदेशः तर्हि स्थानिवद्भावः भवतुक्तरीत्या स्थानिवद्भावः भवतु नाम, परन्तु अत्र अयच् प्रत्ययान्तरं भवति। अयचः प्रत्ययान्तरत्वेन स्थानिवद्भावस्य प्रसक्तिः नास्ति। एवञ्च उभय इत्यत्र नित्यं सर्वनामसंज्ञा प्रवर्तते उभये इति इष्टं रूपं सिद्ध्यति। एवं चेत् अत्र शङ्का क्रियते। इदानीं तय इति नास्ति, साक्षात्
अयच् प्रत्ययः कृतः उभशब्दात् तदानीं टिड्ढाने द्वयसच् दघ्नच् मात्रच् तयप् तयबन्तस्य ङी प्रत्ययः विधीयते स्त्रियाम्। इदानीं तत्र उभशब्दः तयबन्तः न भवति तर्हि तत्र स्त्रियां ङीप् न भवेत् इति दोषः उक्तः। तस्य समाधानमुक्तं टिड्ढाने द्वयसच् दघ्नच् मात्रच् मात्रच् इति अस्ति किल, मात्रच् इति न प्रत्ययः किन्तु मात्र शब्दादारभ्य अयच् इति चकारपर्यन्तं प्रत्याहारः। एवञ्च एतस्य मध्ये उभय अयचः अन्तर्भूतत्वेन कुतः मात्रशब्दादारभ्य अयचः चकारपर्यन्तम्। अतः स्त्रियां ङीप् सिद्ध्यति इति। यदि एवं चेत् अर्थात् मात्रच् इति न प्रत्ययः किन्तु प्रत्याहारः इत्युक्तौ दोषः कति इत्यत्र ङीबापत्तिः दोषः। कति कति किं शब्दात् डति प्रत्ययः डित्वसामर्थ्यात् टिलोपे कति। इदानीम् अयं डति प्रत्ययः प्रत्याहारान्तर्गतः। अत्र प्रत्याहारः कः, मात्रच् इति प्रत्याहारः। कतिशब्दस्य नाम मात्रचः मात्रच् इति प्रत्याहारे डति प्रत्ययस्यापि अन्तर्गतत्वेन कतिशब्दात् ङीबापत्तिः दोषः इत्युक्तौ अयं दोषः परिह्रियते। नैष दोषः नाम अयं दोषः नास्ति। कुतः नास्ति इत्युक्तौ टिड्ढानै इति सूत्रे अतः इति पदम् अनुवर्तते। अकारान्तात् स्त्रियां ङीप् प्रत्ययः टिदादयः ये अदन्ताः ततः ङीप् प्रत्ययः। इदानीं कतिशब्दः अकारान्तः न भवति अतः ङीबापत्तिः नास्ति। भवतु तत्र दोषः वारितः तथापि मात्रच् इत्युक्तं किल, मात्रच् इत्युक्तौ तैलमात्रा घृतमात्रा अत्रापि मात्र इति वर्तते। टिड्ढाने द्वयसच् दघ्नच् मात्रच् मात्र शब्दान्तत्वेन अत्रापि ङीबापत्तिः इति दोषः। तस्य समाधानम् उक्तं टिड्ढाने सूत्रे साहचर्यात् टिड्ढाने द्वयसच् दघ्नच् दघ्नच् प्रत्ययः द्वयसच् दघ्नच् मात्रच् तयप् पूर्वः प्रत्ययः उत्तरः अपि प्रत्ययः तत्साहचर्यात् अत्र मात्रच् प्रत्ययस्यैव ग्रहणम्। अतः प्रत्ययस्यैव अनुकरणं न तु शब्दस्य। एवञ्च घृतमात्रा इत्यादौ ङीबापत्तिः दोषः नास्ति। द्वितीयः अन्यः दोषः जात्याख्यायाम् एकस्मिन् बहुवचनमन्यतरस्याम् इति। एकस्मिन् एकवचने प्रयोक्तव्ये बहुवचनम् अन्यतरस्याम् इति। व्रीहि जातिवाचकः शब्दः। ततः व्रीहिः बहुवचनं व्रीहयः एकवचने तत्र बहुवचनं
इत्युक्तम्। एकवचनमपि तस्य वैकल्पिकत्वेन बहुवचनप्रयोगः वर्तते, एवमेव एकवचनप्रयोगोऽपि वर्तते। इदानीं ङे तस्य बहुवचनं भ्यस्, व्रीहिभ्यः, व्रीहये इति एकवचने प्रयोक्तव्ये व्रीहिभ्यः इति बहुवचनस्य तत्र अतिदेशः। तत्र दोषः उच्यते। अत्रापि एकवचनस्य बहुवचनं नाम भ्यस् इत्यस्य ङेत्वम् अतिदिश्यते, तर्हि घेर्ङिति ङित् प्रत्ययः परत्वेन वर्तते। कुतः ङे ङित् भवति, भ्यस् अयमपि ङित् भवति, तदानीं हरये इत्यत्रेव घेर्ङिति इति गुणः स्यात् इति दोषः उक्तः। अयं दोषः परिहृतः, नैष दोषः, अयं दोषः नास्ति। कुतः नास्ति? अर्धातिदेशात् सिद्धम् इति। अत्र अर्थः अतिदिश्यते, शब्दस्य अतिदेशः नास्ति। अर्थात् एकवचनरूप अर्थे बहुवचनरूपार्थः ङे प्रत्ययस्य स्थाने बहुवचनप्रत्ययः इति शब्दातिदेशः नास्ति, केवलम् अर्थातिदेशः। एवञ्च अत्र स्थानिवत्वस्य प्रसक्तिः नास्ति इति अयं दोषः वारितः। अन्यः दोषः ञाग्रहणे अदीर्घः स्थानिवत् न भवति इति वक्तव्यम् इति। ञाग्रहणे अदीर्घः स्थानिवत् न भवति, कुतः वक्तव्यं? नो चेत् अतिखट्वः खट्वाम् अतिक्रान्तः, अत्यादयः क्रान्ताद्यर्थे द्वितीयया अनेन समासः। खट्वा शब्दः टाबन्तः, खट्वा खट्वाम् अतिक्रान्तः। इदानीं खट्वा शब्दार्थस्य उपसर्जनत्वं वर्तते। अतिखट्वा एवं चेत् अस्याम् अवस्थायां गोस्त्रियोरुपसर्जनस्य उपसर्जनं यः गोशब्दः स्त्रीप्रत्ययान्तञ्च तदन्तस्य ह्रस्वः। इदानीम् अतिखट्वा इति टाबन्तः वर्तते, तस्य उपसर्जनत्वम् उपसर्जनत्वेन गोस्त्रियोरुपसर्जनस्य ह्रस्वः अतिखट्व अतिखट्वः इति। खट्वामतिक्रान्तः अतिखट्वः। अत्र स्थानिवद्भावः स्वीक्रियते। कुत्र? ह्रस्वः आकारस्य ताप् इति प्रत्ययः अस्ति, खट्वा तस्य ह्रस्वः कृतः। स्थानिवद्भावेन आप्त्वं सम्पादितं। तदानीं हल् ञाभ्यो दीर्घात् सुतिस्य पृक्तं हल्, तेन सूत्रेण सुपः लोपः आपद्येत, सुबापत्तिः दोषः। एवं निष्कौशाम्बिः निरादयः क्रान्ताद्यर्थे पंचम्या निष्क्रान्तः कौशाम्ब्याः निष्कौशाम्बिः कौशाम्ब्याः कौशाम्बी शब्दः ङीबन्तः तत्रापि गोस्त्रियोरुपसर्जनस्य इति ह्रस्वः कृतः। तत्र स्थानिवद्भावेन ङीबन्तत्वात् सुलोपः प्रवर्तते, अयं दोषः। तस्य
परिहारः उच्यते। ननु च दीर्घादित्युच्यते इति। दीर्घादित्युच्यते, कुत्र दीर्घादित्युच्यते? हल्न्याभ्यो दीर्घात् सुतिस्य प्रोक्तं हल। हल्न्याभ्यः दीर्घात् दीर्घौ यौ ञापौ इति। तत्र स्थानिवद्भावेन आप्त्वम् आनीतं, परन्तु दीर्घौ ञापौ अत्र न स्तः। निष्कौशाम्बिः एवं अतिखट्वः, अतः अत्र दोषः नास्ति इति। अतिखट्वः निष्कौशाम्बिः इति दोषः उभयत्र सुलोपापत्तिः दोषः कथं वारितः? हल्न्याबिति सूत्रे दीर्घग्रहणं वर्तते, अतः दीर्घ आबन्तत्वं नास्ति, ञन्तत्वं नास्ति, अतः उभयत्र दोषः नास्ति इति। अतः स्थानिवद्भावनिषेधस्य कथन आवश्यकता नास्ति इति। इदानीं पक्षद्वयम् आगतम्। अतिखट्वः इत्यत्र सुलोपवारणाय स्थानिवद्भावनिषेधः वक्तव्यो वा, दीर्घग्रहणं वक्तव्यं वा, किं पुनरत्र ज्यायः इति। अनयोः पक्षयोः मध्ये कः पक्षः स्वीकर्तुं शक्यते इति। स्थानिवद्भावनिषेधपक्षः ज्यायान्। कुतः? यदि स्थानिवद्भावनिषेधपक्षः स्वीक्रियते अतिखट्वाय इत्यत्र याडापत्तिः न भवति। याट् अतिखट्व शब्दः, खट्वाम् अतिक्रान्तः अतिखट्वः, तस्य चतुर्थी विभक्तौ एकवचने यादेशे सुपिचा दीर्घे अतिखट्वा य दीर्घः वर्तते। स्थानिवद्भावेन आबन्तत्वं वर्तते, अतः याडापः इति याट् प्रसज्येत रमायै इतिवत् अत्रापि याट् प्रसज्येत। अतः स्थानिवद्भावनिषेध एव ज्यायान् इति सिद्धान्तितः। तत्र शङ्का क्रियते, स्थानिवत्वेपि दोषः नास्ति। कुतः दोषः नास्ति इत्युक्तौ आबन्तम् अंगं न भवति, यद् अंगं तत् आबन्तं न भवति। कुत्र? अंगम् आबन्तम् आबन्तं खट्वा इति, तत् अंगं न भवति। यत् अंगम् अतिखट्वा तत् आबन्तं न भवति। एवञ्च स्थानिवत्वेपि तस्य अंगत्वाभावेन दोषः नास्ति किल इति केनचित् शङ्का कृता। तस्य परिहारः उच्यते, आबन्तं यदङ्गम् इति न, आबन्तान्तं यदङ्गं ततः परस्य ङिद्वचनस्य याडागमः विधीयते। आबन्तम् आबन्तान्तं यदङ्गम्। एवञ्च स्थानिवत्वे अतिखट्वाय इत्यत्र दोषः स्यात्, तत्परिहाराय
స్థానివత్వ ప్రతిషేధः అవశ్యం వక్తవ్యः इति। पुनः शंका क्रियते अतिखट्वाय सुपि च दीर्घः कृतः अतिखट्वाय भूतपूर्वगत्या आत्वं वर्तते अतः याडापः याट् प्रसज्येत इति पुनः शंका कृता। तस्य परिहारः उच्यते लक्षण प्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणम् इति परिभाषा। लक्षण प्रतिपदोक्तयोः लक्षणं शास्त्रेण यत् निष्पन्नं वर्तते तत् लाक्षणिकं, प्रतिपदोक्तम् अन्यत्। लाक्षणिक प्रतिपदोक्तयोः मध्ये कस्य ग्रहणं? प्रतिपदोक्तस्यैव ग्रहणं। प्रकृते अतिखट्वा इत्यत्र सुपिचा इति दीर्घेन तत्र आकारान्तत्वम् आगतं, नाम एतत् लाक्षणिकं भवति। प्रतिपदोक्तं न, यदि टाबन्तं तर्हि तत् प्रतिपदोक्तम्, एतत् लाक्षणिकं भवति। अतः लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् अतिखट्वाय इत्यत्र भूतपूर्वगतिस्वीकारेपि तत्र दोषः नास्ति। नाम लक्षणप्रतिपदोक्तपरिभाषया तत्र दोषस्य परिहारः भवति इत्युक्तम्। यदि एवं चेत् अर्थात् लक्षणप्रतिपदोक्तपरिभाषया यदि परिहारः यदि स्यात् तर्हि पुनः शंका क्रियते नेत्याः इति। कुतः? स्थानी आदेशः इत्युक्तम्। आदेशः इत्युक्तौ सर्वोऽपि लाक्षणिक एव भवति। यदि लाक्षणिकः तर्हि लक्षणप्रतिपदोक्तपरिभाषया कस्यापि ग्रहणं न भवति। तर्हि स्थानिवद्भावविधानम् अतिदेशविधानं व्यर्थं स्यात्। तदेव उक्तं, न हि इदानीं क्वचिदपि स्थानिवद्भावः स्यात्। कुत्रापि स्थानिवद्भावस्य प्रसक्तिः न स्यात्। कुतः? सर्वमपि लाक्षणिकं स्यात् इत्युक्तौ तस्य परिहारः उच्यते। अर्थात् लक्षणप्रतिपदोक्तपरिभाषया अतिखट्वाय इत्यत्र दोषपरिहारः नैव जातः। तर्हि भूतपूर्वगत्या आत्वम् आश्रित्य तत्र सुलोपः प्राप्नोति इत्युक्तौ समाधानमुच्यते। प्रश्लेषनिर्देशोऽयं नाम हल्ङ्याभ्यो दीर्घात् सुतिस्य पृक्तं हल् ङि ये आ आप् इति प्रश्लेषः क्रियते। ईकारान्तः यः ई, आकारान्तः यः आप्, एवं रीत्या प्रश्लेषः कृतः। प्रश्लेषेण अयमर्थः आगतः। प्रकृते आकारस्य ह्रस्वः जातः, तदनन्तरं सुपि चेति दीर्घः आगतः। आकाररूपः यः आप् इत्युक्तौ अतिखट्वाय इत्यत्र नास्ति, अतिखट्वः इत्यत्रापि नास्ति। ईकाररूपः यः ङीप् निष्कौशाम्बिः तत्रापि नास्ति। अतः अतिखट्वः अथवा अतिखट्वाय इत्यत्र कुत्रापि दोषः नास्ति। अतः स्थानिवत्वप्रतिषेधवचनमेव अवश्यं वक्तव्यम् इति सिद्धम्।
अन्यः दोषः उच्यते अहिभुवोः ईट् प्रतिषेधः इति। कुत्र ब्रुवः पञ्चानाम् आदित आहो ब्रुवः आत्थ ब्रूयि धातुः लट् मध्यमपुरुषैकवचनं सिप् प्रत्ययः ब्रुवः पञ्चानाम् इति सूत्रेण सिपः थलादेशः ब्रूयि धातोः आहादेशः आह थ ततः आहः हकारस्य थकारादेशः आत् थ चर्त्वे आत्थ इति रूपम्। अत्र स्थानिवद्भावेन ब्रूयि धातुत्वम् अतिदिश्यते। तर्हि आत्थ इत्यत्र ब्रवीत् ब्रवीति इतिवत् आत्थ इत्यत्र ईडापत्तिः दोषः। एवमेव अस्ति सिचो पृक्ते इति ईट् विधीयते। कुत्र आसीत् असधातुः लुङ् अस्तेर्भूः असधातोः भू आदेशः उक्तः। तर्हि रूपं किं भवति अभूत्। तत्र स्थानिवद्भावेन असधातुत्वातिदेशे आसीत् इत्यत्रेव अस्ति सिचो पृक्ते अनेन सूत्रेण ईडागमः प्रसज्येत इति। आत्थ इत्यत्र ईडापत्तिः ब्रवीत् अभूत् अत्र अस्ति सिचो पृक्ते ईडापत्तिः दोषः। तस्य परिहारः उच्यते आहेस्तावत् न वक्तव्यः। नाम आत्थ तत्र ईडापत्तिः दोषः नास्ति। यदि तत्र स्थानिवद्भावः तर्हि आत्थ इत्यत्र ईडापत्तिः इत्युक्तं किल, परन्तु आहः थ आदेशः विधीयते। आहः हकारस्य थकारः कदा झलिपरे। इदानीं थवचनं व्यर्थं स्यात्। तत्र भूतपूर्वगतिः भवतु इत्युक्तौ तिप्तस्जि सर्वेपि जलादयः भवन्ति। तर्हि आहस्थः आहः थविधानं व्यर्थं स्यात्। अर्थात् सर्वत्रापि यदि हकारस्य थकारः स्यात् तर्हि आह इति आदेशस्य स्थाने आत् इत्येव भवत्। थवचनं व्यर्थं सत् ज्ञापयति। किं ज्ञापयति? अत्र ईडागमः न भवति अथवा अत्र स्थानिवद्भावः न भवति इति ज्ञापयति। अनन्तरम् अन्यः दोषः अभूत्। अत्र स्थानिवद्भावेन असधातुत्वातिदेशे किं भवति? अस्ति सिचो पृक्ते ईडागमः प्राप्नोति इति। अयमपि दोषः वार्यते। कथम्? अस्ति सिचो पृक्ते इत्यत्र द्विसकारकः निर्देशः। अस् सान्तः यः असधातुः इति। प्रकृते अभूत् इत्यत्र तादृशशब्दस्वरूपं नास्ति। अतः ईडापत्तिः दोषः अत्र नास्ति इति अयं दोषः वारितः। अन्यः दोषः उच्यते वृद्धितत्वप्रतिषेधः इति। वधादेशे वृद्धितत्वप्रतिषेधः
వధకః హనధాతుః హనధాతోః నువల్ ప్రత్యయః బహుళం తణి इति वार्तिकेन वधादेशे वधकः इति रूपम् प्रकृते वध इत्यस्य स्थानिवद्भावेन हनधातुत्वम् अतिदिश्यते तदानीं वृद्धिः प्राप्नोति अंगत्वेन अत उपधायाः इति वृद्धिः प्राप्नोति एवमेव हनस्थो चिन्नमुलोः अनेन सूत्रेण तकारादेशोऽपि प्राप्नोति इति अयं दोषः दत्तः तस्य परिहारः उच्यते पूर्वं किमुक्तं हनधातोः निवुल् प्रत्ययः इत्युक्तं तर्हि नित्प्रत्ययपरत्वेन वृद्धिः प्राप्नोति एवं तत्वं प्राप्नोति आदेशः प्राप्नोति परन्तु अयं नायं नुवल् किन्तु औणादिकः क्वन् प्रत्ययः क्रियते अतः नित्प्रत्ययपरत्वाभावेन वृद्धेः प्राप्तिः नास्ति एवं नित्वाभावेन दोषद्वयमपि तत्र वार्यते एकः दोषः वृद्ध्यापत्तिः द्वितीयः दोषः तत्वापत्तिः वस्तुतस्तु वधादेशः अकारान्तः अतः अदुपधत्वाभावेन वृद्ध्यापत्तिः नास्ति केवलं तत्वापत्तिः दोषः अयं दोषः वार्यते कुतः अयं वुल् प्रत्ययः न किन्तु क्वन् प्रत्ययः इति अन्यः दोषः उच्यते इन्निषेधः प्राप्नोति इति कुत्र आवधिशेष्ट आङ्पूर्वात् हनधातोः लिङ् आशीर्लिङ् हनोवधलिङि तेन सूत्रेण हनधातोः वधादेशे आवधिशेष्ट इति रूपम् तत्र हन्धातुत्वम् अंगत्वम् अतिरिष्टम् तदानीम् एकाच उपदेशेनुदात्तात् अनेन सूत्रेण इन्निषेधः प्राप्नोति तस्य प्रतिषेधः वक्तव्यः इति आवधिशेष्ट इत्यत्र इडागमः इष्टः इदानीम् एकास्त्वेन अंगत्वेन च एकाच उपदेशे अनुदात्तात् इति इन्निषेधात् आर्धधातुकस्येड्वलादेः इति सूत्रेण इडागमः न भवेत् इति दोषः स्थानिवत्वाङ्गीकारे प्रदर्शितः तस्य परिहारः उच्यते नैष दोषः अयमपि दोषः नास्ति अर्थात् अस्यापि परिहारः उच्यते इति आद्युदात्त निपातनं करिष्यते इति एकाच उपदेशे अनुदात्तात् यदि अनुदात्तः तदानीमेव इन्निषेधः भवति इदानीम् आद्युदात्त निपातनं कृतं तर्हि अत्र एकाच इति इन्निषेधस्य प्राप्तिः नास्ति तर्हि कश्चन वदति उपदेशकाले आद्युदात्त निपातनं कार्यम् अर्थात् उपदेशिवद्भावः वक्तव्यः उपदेशकाले नो चेत् प्रत्ययस्वरादीनामपि बाधः स्यात् इति शङ्का कृता अतः तत्परिहाराय किं वक्तव्यम् इत्युक्तम् उपदेशिवद्भावः
उपदेशकाले इति इत्युक्तौ उपदेशिवद्भावस्य आवश्यकता नास्ति। कुतः? नैष दोषः। आर्धधातुकस्येड्वलादेः एका च उपदेशेऽनुदात्तात् आर्धधातुके इति वर्तते। आर्धधातुके इति विषयसप्तमी, नाम आर्धधातुकप्रत्ययोत्पत्तेः पूर्वमेव नाम आर्धधातुकप्रत्ययः उत्पद्यते इति संभावना वर्तते। तदानीं तत्र आद्युदात्तः तत् प्रसज्यते। अतः अनुदात्तत्वाभावेन एका च उपदेशेऽनुदात्तात् इति इन्निषेधस्य प्रसक्तिः नास्ति इति अयमपि वधकः आवधिशिष्ट इत्यत्र इन्निषेधः इति यः दोषः प्रदर्शितः सः दोषः परिहृतः। अन्यः दोषः उच्यते आकारान्तात् नुक्षुकोः प्रतिषेधः वक्तव्यः इति। आकारान्तात् नुक्षुकोः नुगागमः प्राप्नोति, अन्यत्र शुगागमः प्राप्नोति, तयोः प्रतिषेधः वक्तव्यः इति। कुत्र नुगागमः कुत्र शुगागमः? विलापयति विपूर्वात् ली धातोः निच् प्रत्ययः। विभाषालीयतेः अनेन सूत्रेण आत्वं विलायि अर्तिह्री व्लीरि क्नोयि क्ष्मायातां पुण्णौ अनेन सूत्रेण पुगागमः। अर्तिह्री इति सूत्रेण पुगागमः। विलापि विलापयति। इदानीम् आकारान्तस्य ला इत्यस्य स्थानिवद्भावेन ली धातुत्वात् लीलोः नुग्लुकौ नुगागमः प्राप्नोति। तस्य प्रतिषेधो वक्तव्यः। अयमेकः दोषः। एवं भी धातोः निच् प्रत्यये बिभेतेः हेतुभये अनेन सूत्रेण आत्वे अर्तिह्री व्लीरि अनेन सूत्रेण पुगागमे भापि भापयति। अत्र भा इत्यस्य स्थानिवद्भावेन भी धातुत्वात् भियो हेतुभये शुक् इति सूत्रेण शुगागमः प्राप्नोति इति दोषद्वयमुक्तं। कदा? स्थानिवत्वे। स्थानिवत्वाङ्गीकारे अयं सप्तमः दोषः। तस्य प्रतिषेधो वक्तव्यः इति। अयमपि दोषः परिह्रियते। विलापयति इत्यत्र दोषः, भापयति इत्यत्र दोषः। कथं परिह्रियते? लीलोः नुग्लुकौ इति किल। अन्यत् सूत्रं भियो हेतुभये शुक्। सूत्रद्वयेपि ईकारः प्रश्लिष्यते। ईकारान्तः यः ली, ईकारान्तः यः भी इति। ईकारान्तः यः इति ईकारप्रश्लेषेण अर्थलाभात् अत्र ईकारान्तत्वं नास्ति। अतः विलापयति इत्यत्र नुगापत्तिः नास्ति, भापयति इत्यत्र शुगापत्तिः नास्ति। एवं रीत्या स्थानिवत्वस्वीकारे सप्त दोषाः उक्ताः, ते सप्तदोषाः परिहृताः। एते सप्तदोषाः अस्मिन् पाठ्यांशे विवेचिताः। अन्ये ये अवशिष्टाः दोषाः वर्तन्ते पाठ्यान्तरे विवेचयिष्यन्ति।